हरये नमः गुरुवायूरप्पा चरणं नारायणाखिलगुरो भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द दशकं 13 हिरण्याक्षवदम् हिरण्याक्षं दावद्वरदभवधन्वेक्षणपरं चरन्तं सांवर्ते पयसि निजजङ्घापरिमिते भवद्भक्तो गत्वा कपटपडुतीर्नारदमुनिः शनैरुचे नन्दन् धनुजमभिनिन्तं स्तवबलम् स मायावी विष्णुर्हरति भवदीया वसुमती प्रभो कष्टं कष्टं किमितमिति तेनाभिगतितः नदन् क्वासौ क्वासाविति स मुनिना दर्शितपथः भवन्तं सम्प्राप धरणिधरमुद्यन्त उदगात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तं दिदिसुदमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा भयोदावादाय प्रसभमुतयुङ्क्ता मृदविदौ गदापानौ दैते त्वमपि गृहीतोन्नतगतः नियुद्धेन क्रीडन् गडगडरवोद्गुष्टवियता रणालोकौ सुख्यान् मिलति सुर सङ्खे धृतममुं निरुन्त्यासन्त्याद प्रथममिति दात्रा जगदिशे गतोन्मर्ते तस्मिन् तव खलु गताया दिदिभुवः गतात् गादात् भूमौ झटिति पतितायामहः भोः मृदुस्मेरास्यस्त्वं धनुजकुलनिर्मूलनचनं महाचक्रं स्मृत्वा करभुविदधानोरुरुचिषे ततक्षूलं कालप्रतिमऋषिदैत्ये विसृजति द्वये चिन्तत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या सकलु विदुदं स्वां समदनो गलन्माये मायाः त्वयि किल जगन्मोहनगरीः भवच्चक्रज्योतिष्कनलवनिपातेन विदुते ततो मायाचक्रे विततगन रोषाधमनसं करिष्ठाभिः मुष्टि प्रहृतिभिरभिघ्नन्तमसुरं कराग्रेण स्वेन श्रवणपथमूले निरवधिः महाकायः सोऽयं दवकरसरोजप्रमथितः गलद्रक्तो वक्त्रात् अपददृषिभिः श्लाघितहतिः तथा त्वामुत्ताम प्रमदभरविद्योधिहृदयाः मुनीन्द्राः सान्त्राभिः स्तुतिभिरनुवन्नद्वरदनुं त्वचिच्छन्दो रोमस्वपि कुशघनः चक्षुषि कृतं चतुर्होदारोऽङ्ग्रौ सृकपिवदने सोदरयिडा ग्रहाजिह्वायां ते परपुरुषकर्णे च समसाः विभो सोमो वीर्यं वरदकलदेशभ्युपसतः मुनीन्द्रैः इत्यादि स्तवनमुखरैः मोदितमनाः महीयस्यामूर्ध्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुकरसविकारी मधुरिपो
निरुन्त्यारोघं मे सकलमपि वातालयपते हरे नमः गुरुवायूरप्पा चरणं नारायणाखिलगुरो भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा